नित्याभूषा निगमशिरसां निस्समोत्तुङ्गवार्ता कान्तो यस्या कचविलुलितैः कामुकोमाल्यरत्नैः सूक्त्या यस्या श्रुतिसुभगया सुप्रभाता धरित्री सैषा देवी सकलजननी सिञ्चितान्मामपाङ्गैः माता चेत् तुलसी पिता यदि तव श्रीविष्णुचित्तो महान् भ्राता चेद्यतिशेखरः प्रियतमः श्रीरङ्गधामा यदि ज्ञातारस्तनयास्त्वदुक्तिसरसस्तन्येन संवर्धिताः गोदा देवी कथं त्वमन्यसुलभा साधारणा श्रीरसी कल्पादौ हरिणा स्वयं जनहितं दृष्ट्वैव सर्वात्मना प्रोक्तं स्वस्य च कीर्तनं प्रपदनं स्वस्मै प्रसूनार्पणम् सर्वेषां प्रकटं विधातुमनिशं श्रीधन्विनव्ये पुरे जातां वैदिकविष्णुचित्ततनयां गोदामुदारां स्तुमः आकूतस्य परिष्क्रियामनुपमामासेचनं चक्षुषोः आनन्दस्य परम्परामनुगुणामारामशैलेशितुः तद्दोर्मध्यकिरीटकोटिघटितस्वोच्छिष्टकस्तूरिका माल्यामोदसमेधितात्मविभवां गोदामुदारां स्तुमः इति श्रीगोदादेवी चतुश्लोकी सम्पूर्णम्।